सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। 38तमः श्लोकः। समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिर्यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव। पदच्छेदः। समुन्मीलत् संवित्कमलमकरन्दैकरसिकं भजे हंसद्वन्द्वं किमपि महतां मानसचरं यदालापात् अष्टादशगुणितविद्यापरिणतिः यत् आदत्ते दोषात् गुणम् अखिलम् अद्भ्यः पयः इव। अन्वयः। हे भगवति, समुन्मीलत् संवित् कमलमकरन्दैकरसिकं महतां मानसचरं किमपि हंसद्वन्द्वं भजे यदालापात् अष्टादशगुणितविद्यापरिणतिः यत् दोषात् अखिलं गुणम् अद्भ्यः पयः इव आदत्ते। आज्ञाचक्रस्य विशुद्धिचक्रस्य च अनन्तरम् अनाहतचक्र अधिदेवते स्तौति। अथ अनाहतचक्र अधिदेवते परमहंसनाथ परमहंसाम्बाख्ये स्तौति। हे भगवति, अहं हंसद्वन्द्वं भजे। किं लक्षणं हंसद्वन्द्वम् अहं भजे? समुन्मीलत् संवित् कमलमकरन्दैकरसिकं महतां मानसचरं किमपि हंसद्वन्द्वं भजे। समुन्मीलत् संवित् कमलमकरन्दैकरसिकम्। समुन्मीलत् विकसत् प्रकाशमानं संवित् कमलं। संवित् ज्ञानं ब्रह्मज्ञानं तदेव कमलं। संवित् कमलं ज्ञानकमलं। तत्र मकरन्दः पुष्परसः, ब्रह्मानन्दः ब्रह्मसुखं। सः च असौ एकश्च। यद्वा एकश्च असौ रसिकश्च इति एकरसिकः मकरन्देन एकरसिकम्। एकरसिकं नाम असाधारण उत्सुकं, मुख्यम्, अतीव तत्परं। तादृशं हंसद्वन्द्वम्। हंसस्य कमलमकरन्दपानं स्वभावः। अत्र कमलं हृदयमध्ये अनाहत नामकं 12 कमलं। समुन्मीलन्ती या असौ संविच्च सा एव कमलमकरन्दः तत्र रसिकम् इति वा। हृदय कमलगतानुभवविशेष पुष्परसास्वादन परम् हंसद्वन्द्वम्। पुनः महतां मानसचरं योगीश्वराणां महाशयानां महात्मनां सनकादीनां यम नियमादि अष्टांग संपन्नयोगयुक्तानां मानसचरं मानसे चरतीति। कैलासे मानससरः अस्ति। मानससरसि हंसानां वासः। अत्र मानसशब्देन मनसि मानससरत्वम् आरोप्यते। महतां ज्ञानगोचरम् इति भावः। तादृशं किमपि अनिर्वाच्यं निरुपमम् इदन्तया निर्देष्टुम् अशक्यम्। स्वानुभवैकसंवेद्यत्वात् इदमित्थमिति निर्वक्तुम् अशक्यम् अनिर्वचनीयं हंसद्वन्द्वम्। हंसी च हंसश्च तौ तयोः हंसयोः द्वन्द्वं मिथुनम्। शिव शक्तिसम्पुटितं हंसेश्वर हंसेश्वरी रूपं भजे।
अहं सेवे, अहं भजामि। यदालापात्, यस्य हंसद्वन्द्वस्य आलापात्, भाषणात्, कलकूजनात्, उमामहेश्वरसंवादात्, अष्टादशगुणितविद्यापरिणतिः, अष्टादशविद्याः आलापरूपेण परिणताः इत्यर्थः। हंसमिथुनस्य स्वेच्छालापः, परस्परालापः एव अष्टादशविद्यापरिणामः इति। चत्वारो वेदाः, उपवेदाश्चत्वारः, षड्वेदाङ्गानि, पुराण न्याय मीमांसा धर्मशास्त्राणि एवं अष्टादश विद्यानां परिणतिः हंसद्वन्द्वस्य आलापात् अस्ति। पुनः यत् हंसद्वन्द्वं दोषात् अखिलं गुणम् आदत्ते, दोषात्, दोषं त्यक्त्वा अखिलं गुणम् आदत्ते, समस्तं गुणविशेषं दोषात् गुणं पृथक्कृत्य गृह्णाति। कथमिव? अद्भ्यः पयः इव। अद्भ्यः जलेभ्यः, उदकेभ्यः पयः इव, दुग्धमिव, जलात् क्षीरमिव आदत्ते। उपसर्गपूर्वकात् दा धातोः आत्मनेपदे लट्लकारे प्रथमपुरुषे एकवचनं, गृह्णाति स्वीकरोति इति। जलरूपं दोषं परित्यज्य सारभूतं क्षीरभागं हंसः यथा आदत्ते तथा। परस्पर मिश्रित नीरक्षीरविवेचनं हंसस्य स्वभावः इति वयं जानीमः। भवानी शङ्करयोः साधकानामपि दोषेभ्यो गुणमेव स्वीकर्तुं विवेचनसामर्थ्यं सिद्ध्यति इति भावः। उपासकाः परमहंसमिथुनम् अनाहतचक्रनामके संवित्कमले उपासते चेत् अष्टादशविद्यासिद्धिः तथा आत्मानात्मविवेकश्च तेषां भवति इति व्यञ्ज्यते। समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम्। यदालापादष्टादशगुणितविद्यापरिणतिर्यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।